तमातिथ्य क्रियासान्तरथक्षोभ परिश्रमं पप्रच्छ कुशलं राज्ये राज्याश्रम मुनिं मुनिः तम् आतिथ्य क्रियासान्तरथक्षोभ परिश्रमं पप्रच्छ कुशलं राज्ये राज्याश्रम मुनिं मुनिः मुनिं मुनिः इति अनुप्रासात् पप्रच्छ लिट्लकारस्य प्रथमपुरुष एकवचनान्तरूपं प्रच्छ धातोः पृष्टवान् अपृच्छत् इत्यर्थः पप्रच्छ किं पप्रच्छ कुशलं पप्रच्छ कुत्र कुशलं पप्रच्छ राज्ये कुशलं पप्रच्छ कः पप्रच्छ मुनिः पप्रच्छ कं पप्रच्छ राज्याश्रम मुनिं पप्रच्छ प्रच्छ धातोः द्विकर्मकत्वात् कुशलं पप्रच्छ राज्याश्रम मुनिं पप्रच्छ इत्यत्र द्विकर्मकत्वं तुह्यास् पच् दण्ड् रुधि पर्छि छिब्लु इत्यादि कारिकया षोडशधातूनां द्विकर्मकत्वम् अकथितं च इति सूत्रेण सिद्ध्यते मुनिः राज्याश्रम मुनिं राज्ये कुशलं पप्रच्छ इत्येव अत्र राज्यमेव आश्रमः तस्मिन् मुनिरिव मुनिः राज्याश्रम मुनिः दिलीपः तं दिलीपं सः तस्यापि वृत्तिः तस्यापि दिलीपस्यापि राज्ये वृत्तिः यद्यपि राज्ये अयोध्या नगर्यां स्थितः प्रासादे तस्य वासः तथापि राजगृहे प्रासादे नाम राजगृहे तस्य वसति तथापि तस्य वृत्तिः मुनिवृत्तिरिव आसीत् इति अत्र ध्वन्यते राज्यमेव आश्रमः नियतजीवनं तस्य इति वयं ज्ञातुं शक्नुमः अत्र अनेन नियतजीवनमेव तस्य नियतजीवनं नयचक्षुः सः आसीत् नियतजीवनं तस्य आसीत् गुणवत्ता तस्य आसीत् इति कृत्वा राज्याश्रममुनिं तं पुनः कीदृशं तम् आतिथ्यक्रिया अतिथिसत्कारक्रिया इत्यर्थः अतिथिसत्कारः तस्य कृतः आसीत् अतिथिसत्कारः तस्य आसने उपवेश्य पाद्यम् अर्घ्यं हस्तक्षालनार्थम् अर्घ्यं पादक्षालनार्थं पाद्यं तदनन्तरम् आचमनं तदनन्तरम् फलाहारं दत्वा तस्य पूजामपि कृत्वा तस्य आश्वासं कृत्वा सः श्रान्तः आसीत् किल रथक्षोभ परिश्रमः आसीत् रथमार्गेण रथेन आगतः तेन यः परिश्रमः अभूत् तेन कारणेन तस्य परिश्रमः इदानीम् अपगतः आसीत् आतिथ्यक्रियया शान्तः आसीत् सः रथक्षोभपरिश्रमः तस्य परिश्रमः अपगतः अतिथिसत्कारेण इत्यर्थः सः तत्र विश्रामपूर्वं सः उपविष्टवान् तस्य एषि वातानुकूलम् इत्यादिकं कृत्वा तस्य नव्यपानादिकं दत्वा यथा जम्बीरफलरसादिकं दत्वा तस्य श्रमपरिहारः कृतः इत्यर्थः आतिथ्यक्रियासान्तरथक्षोभपरिश्रमं तं राज्याश्रममुनिं दिलीपं वसिष्ठः मुनिः राज्ये कुशलं पप्रच्छ सर्वं सम्यक् चलति वा समीचीनव्यवस्था एव अस्ति वा तत्र प्रजाः सन्तुष्टाः भवन्ति प्रजाः भयरहिताः भवन्ति वा इत्यादिकं सर्वं तस्य वित्तस्य का स्थितिः आर्थिकदशायाः राज्यस्य का स्थितिः इत्यादिकं पृष्ट्वा इत्यर्थः मुनिः अतिथ्यर्थम् आतिथ्यम् अतिथेर्न्यः इति ञप्रत्ययः आतिथ्यस्य क्रिया तया शान्तः रथक्षोभेन यः परिश्रमः सः यस्य सः तं तथोक्तं
राज्यमेव आश्रमः तत्र मुनितुल्यम् इत्यर्थः। तं दिलीपं राज्ये कुशलं पप्रच्छ। पृच्छतेस्तु द्विकर्मकत्वम् इत्युक्तम्। यद्यपि राज्यशब्दः पुरोहितादिषु अन्तर्गतत्वात् राजकर्मवचनः तथाप्यत्र सप्ताङ्गवचनः। तस्य कः अर्थः इदानीं पश्यामः। उपपन्नं ननु शिवं सप्तस्वङ्गेषु इत्युत्तरविरोधात् तथाह मनुः किं वदति? स्वामी अमात्य पुरं राष्ट्रं कोशदण्डौ तथा सुहृत् इति राज्यस्य सप्ताङ्गानि। स्वामी नाम राजा, अमात्यः नाम मंत्री, मंत्रिगणः इति वा, पुरं नाम राजधानी, राष्ट्रं नाम देशं, कोशः नाम ट्रेशरी, दण्डः नाम जस्टिस जुडिशरी, ट्रेशरी जुडिशरी, तथा सुहृत्, सुहृत् नाम फ्रेंड्स, फ्रेंड्स नाम अत्र सुहृत् देशः, प्रतिवेश्म देशाः सुहृत् देशाः भवेयुः इत्यर्थः। We should be surrounded by friendly countries. We should generally be surrounded by friendly countries. It is a very important part of an independent kingdom. Swami Amatya Puram Rashtam Kosalandau Tatha Suhut Saptaitani Samastani Loke Asmin Rajyam Uchyate. Rajyam Nama Etadeva Ityartha. Iti Tatra Brahmanam Kusalam Prichet Kshatrabandhum Anamayam. ब्राह्मणं कुशलं पृच्छेत्। ब्राह्मणः कुशली वा इत्येव प्रष्टव्यः। क्षत्रबन्धुः क्षत्रियः अनामयं, तस्य रोगः न अस्ति किल इत्येव। तस्य स्वास्थ्यव्यवस्था कथं, समीचीनमस्ति वा, स्वास्थ्यं समीचीनमस्ति वा, देह बलिष्ठत्वं तस्य भवेत् इत्यर्थः। वैश्यं क्षेमं, क्षेमं नाम प्राप्तस्य संरक्षणं एव क्षेमं, कंसोलिडेशन इति वदामः। योगः अप्राप्तस्य प्राप्तिः, इष्टस्य प्राप्तिः योगः, क्षेमं तस्य रक्षणं, तस्य संरक्षणं। Consolidation is more important for a trader than fresh income. He may get fresh income. He will definitely व्यापारे तो आयः भवत्येव, आयः भवति, तस्य संरक्षणं कुर्यात् इत्येव। व्ययः न करणीयः, व्यर्थव्ययः न करणीयः इत्यर्थः। वैश्यं क्षेमं समागम्य शूद्रम् आरोग्यमेव च। शूद्रः कर्मकरः भवति, कर्मचारी भवति इति तस्य आरोग्यव्यवस्था अरोगता स्यात्, नो चेत् सिक् लीव् प्राप्य अपगच्छेत् इति कृत्वा शूद्रम् आरोग्यमेव च इति मनुवचने सत्यपि तस्य राज्ञः महानुभावत्वात् ब्राह्मणोचितः कुशलप्रश्नः। वसिष्ठेन किं प्रष्टव्यमासीत्? अनामयः अस्ति वा इत्येव। सः तु क्षत्रबन्धुः, क्षत्रियः इति कृत्वा तस्य स्वास्थ्यव्यवस्था, स्वास्थ्यव्यवहारः कीदृशः इति प्रष्टव्यमासीत्। परन्तु मुनिः कुशलं पप्रच्छ। कारणं किम्? मुनिः इति दिलीपस्य विशेषणमस्ति। मुनिवृत्तिरेव आसीत्, तस्य जीवनं मुनिवृत्तिरासीत् इति कृत्वा मुनितुल्यः, विप्रतुल्यः आसीत्, द्विजतुल्यः आसीत्। द्विजो नाम क्षत्रियः अपि द्विजः, वैश्यः अपि द्विजः एव। अत्र विप्रतुल्यः ब्राह्मणतुल्यः आसीत् दिलीपः इति कृत्वा कुशलप्रश्नं सञ्जातं। तत्र ब्राह्मणं कुशलम् इति महानुभावत्वात् ब्राह्मणोचितः कुशलप्रश्न एव कृतः इत्यनुसन्धेयम्। अत एव उक्तं राज्याश्रममुनिमिति। आतिथेयस्तमातिथ्य विनीताध्वपरिश्रमम्। तमातिथेय इति अत्र किमासीत्? तमातिथ्य क्रियासान्त रथक्षोभपरिश्रमम्। अत्र आतिथेयस्तम् आतिथेयः तम् आतिथ्यविनीत अध्वपरिश्रमम्
पप्रच्छ कुशलं राज्ये राज्याश्रम मुनिः द्वितीयपङ्क्तिस्तु समाना एव परन्तु प्रथमपङ्क्तिः किञ्चित् भिद्यते आतिथेयः नाम अतिथिसत्कारं यः जानाति सम्यक् सः आतिथेयः आतिथेयः मुनिः सः अतिथिना सह कथं व्यवहर्तव्यः इति स जानाति सम्यक्तया इति कृत्वा आतिथेयः तं दिलीपं कीदृशं दिलीपम् आतिथ्य विनीत अध्वपरिश्रमम् अध्व नाम मार्गपरिश्रमं मार्गपरिश्रमः विनीतः अपगमितः विनीतः नाम अपगमितः इत्यर्थः दिलीपः आतिथ्येन विनीताध्वपरिश्रमः अभूत् इति कृत्वा आतिथ्य विनीताध्वपरिश्रमं राज्याश्रम मुनिं दिलीपम् आतिथेयः मुनिः राज्ये कुशलं पप्रच्छ सः ऋषिः राजानं परन्तु अत्र ऋषि राजानम् इत्यस्ति षलोपे पूर्वस्य दीर्घोणः इत्यनेन ऋषिः इत्यस्य विसर्गस्य लोपः पूर्वस्य दीर्घश्च ऋषि राजान् इति रोरि इति सूत्रेण विसर्गस्य लोपः षलोपे पूर्वस्य दीर्घोणः इत्यनेन इकारस्य ईकारः ऋषिः राजानम् इति अत्र सन्धिकार्यं कृतं सन्धिविच्छेदे सः ऋषिः इति भवति राजानं राज्यमेव तपोवनं तत्र ऋषिमिव राज्ये कल्याणं पृष्टवान् कल्याणं नाम कुशलम् अतिथिसाधुः पूजाकुशलः आतिथेयः नाम आतिथ्यसाधुः आतिथेयः पूजाकुशलः अतिथ्यर्थं चरण क्षालन आसन पुष्पादिदानम् आतिथ्यं तेन निवारितः मार्गखेदः यस्य खेदः नाम श्रमः खेदः नाम श्रमः इत्यर्थः 40 वर्ष पूर्वं दूरदर्शन एव आसीत् किल दिल्ली दूरदर्शन दिल्लीतः प्रसारणम् अभूत् टीवी मध्ये तदा ब्लैक एंड व्हाइट टीवी आसीत् अत्रत्यः सर्वे जानीयुः इत्येव अहं मन्ये तदा रुकावट के लिए खेद है रुकावट के लिए खेद है इति तत्र मध्ये सूचना आगच्छन्नेव आसीत् रुकावट के लिए खेद है रोधार्थम खेदः रोधार्थम we regret this interruption is regretted इति खेदः तादृशखेदः मार्गखेदः यस्य पठामः श्लोकं तमादित्य क्रियासान्तरथक्षोभपरिश्रमं पप्रच्छ कुशलं राज्ये राज्याश्रमं मुनिः अग्रे वसिष्ठः दिलीपस्य रथसञ्चलनखेदम् आतिथ्यक्रियया दूरीकृत्य तं राज्ये कुशलं पृष्टवान्